शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम्
शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम्
शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम्
शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम्
शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम्
शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणतोऽस्मि सदा शिवम् शिवं शिवकरं शान्तं शिवात्मानं